श्रीगुरुभ्यो नमः हरिः ॐ दुर्वासूक्तम् ॐ देवी शतमूला शताङ्कुरा सर्वगं हरतु मे पापं दुर्वा दुःस्वप्ननाशनि काण्डात् काण्डात् प्ररोहन्ति परुषः परुषः परी एवानो दुर्वे प्रतनु सहस्रेण शतेन च या शतेन प्रदनोषि सहस्रेण विरोहसि तस्यास्ते देवीष्टके विधे महविषावयम् अश्वक्रान्ते रथक्रान्ते विष्णुक्रा आं देवसुन्धरा शिरसा धारयिष्यामि रक्षस्व मा आं पथे पथे ॐ शान्ति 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 हरिः ओ